श्रीशनैश्चरक्षास्तवः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्।
शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीर मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु
स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठनिभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कंदो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः इति श्री शनैश्चररक्षास्तवः सम्पूर्णम्।